तनुर्वेः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः साक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः भद्रं कर्णेभिः देवाः भद्रं पश्येमाशभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापावतः सर्वाः अस्मादस्माद्विदो मुदः अग्निर्वायुश्च सूर्यश्च सहनन्द्रस्वरन्तिया वायुवश्वानरश्मिपदयः मरीच्यात्मानो द्रुहः देव्यर्भुवनसुवरी पुत्रवत्वायने सुरा वज्रं देवीरजिताश्च भुवनं देवसुवरी आदित्यादितिं देवी योनिनोत्तमभीषदा शिवा शङ्खमा भवन्तु दिव्यापौषधयः सिमरेता सरस्वती अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिः शुक्लाम्बरधरं विश्वं शशिवर्णं